ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य षोडशः पाठः। षोडशः अकारान्तः पुल्लिङ्गः षोडशशब्दः प्रथमाविभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमाविभक्तिः एकवचनं। षोडशः विशेषणं पाठः विशेष्यः। षट् च दश च षोडश षोडशानां पूरणः षोडशः 16वां पाठ। उद्यमे सिद्धिः प्रतिवसति। उद्यमे अकारान्तः नपुंसकलिङ्ग उद्यमशब्दः सप्तमे विभक्तिः एकवचनं। सिद्धिः इकारान्तः स्त्रीलिङ्गः सिद्धिशब्दः प्रथमा विभक्तिः एकवचनं। प्रतिवसति प्रतिपूर्वक वसनिवासे धातुः लट्लकार प्रथमपुरुषः एकवचनं। परिश्रम में सिद्धि रहती है। अथ कदाचित् तृषार्थः कोऽपि वायसः जलमधिगन्तुं शुचिरम् अभ्रमत् स्थानात् स्थानम्। अथ अव्ययः कदाचित् अव्ययः तृषार्थः अकारान्तः पुल्लिङ्गः तृषार्थशब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनामपुल्लिङ्गः किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः वायसः अकारान्तः पुल्लिङ्गः वायसशब्दः प्रथमा विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनम्। अधिगन्तुम् अव्ययः। शुचिरम् अकारान्तः नपुंसकलिङ्ग सुचिरशब्दः द्वितीया विभक्तिः एकवचनम्। अभ्रमत् भ्रमु अनवस्थाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। स्थानात् अकारान्तः नपुंसकलिङ्ग स्थानशब्दः पञ्चमे विभक्तिः एकवचनं। स्थानम् अकारान्तः नपुंसकलिङ्ग स्थानशब्दः द्वितीया विभक्तिः एकवचनं। तृषार्थः कः विशेषणे वायसः विशेष्यः। तृषया आर्तः तृषार्थः। सुष्ठुचिरं सुचिरम। किसी समय कोई प्यासा कौवा जल ढूंढने के लिए बहुत समय तक स्थान से स्थान को घूमा। एक स्थान से दूसरे स्थान को घूमा। परम न कुत्रापि तत् प्राप्तवान्। परम अव्ययः न अव्ययः कुत्र अव्ययः अपि अव्ययः तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। प्राप्तवान् तकारान्तः पुल्लिङ्गः प्राप्तवत् शब्दः प्रथमा विभक्तिः एकवचनं। पर उसको कहीं भी प्राप्त नहीं किया। ततः शुष्कवदनः परिश्रान्तश्चासौ प्राप्तः किमप्युद्यानं। ततः अव्ययः शुष्कवदनः अकारान्तः पुल्लिङ्गः शुष्कवदनशब्दः प्रथमा विभक्तिः एकवचनं। परिश्रान्तः अकारान्तः पुल्लिङ्गः परिश्रान्तशब्दः प्रथमा विभक्तिः एकवचनं। असौ च अव्ययः असौ सर्वनामपुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। प्राप्तः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम्। अपि अव्ययः उद्यानम् अकारान्तः नपुंसकलिङ्ग उद्यानशब्दः द्वितीया विभक्तिः एकवचनं। शुष्कवदनः परिश्रान्तः असौ विशेषणानि वायसः विशेष्यः। प्राप्तः विशेषणं। किं विशेषणम् उद्यानं विशेष्यः। शुष्कं वदनं यस्य सः शुष्कवदनः। परितः श्रान्तः परिश्रान्तः। उसके बाद सूखा मुँह वाला थका हुआ वह किसी उद्यान को प्राप्त हुआ। तत्र ही भाग्येन दृष्टवान् जलकुम्भं। तत्र अव्ययः हि अव्ययः भाग्येन अकारान्तः नपुंसकलिङ्ग भाग्यशब्दः तृतीया विभक्तिः एकवचनं। दृष्टवान् तकारान्तः पुल्लिङ्गः दृष्टवत् शब्दः प्रथमा विभक्तिः एकवचनं। जलकुम्भम् अकारान्तः पुल्लिङ्गः जलकुम्भशब्दः द्वितीया विभक्तिः एकवचनं। वहाँ भाग्य से जलस्य कुम्भः जलकुम्भः तं जलकुम्भम्। वहाँ भाग्य से पानी का घड़ा देखा गया। उपविश्य च तस्योपान्ते जलं पातुमयतत। उपविश्य अव्ययः च अव्ययः तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनम्। उपान्ते अव्ययः जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनं। पातुम् अव्ययः अयतत। यति प्रयत्ने धातुः लङ्लकार प्रथमपुरुषः बहुवचनम् एकवचनं।
और उसके पास बैठकर जल पीने को यत्न किया, किंतु स्वल्पमेव जलमासीत् तस्मिन् घटे। किंतु अव्ययः स्वल्पम् अकारान्तः नपुंसकलिंग स्वल्प शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः जलम् अकारान्तः नपुंसकलिंग जल शब्दः प्रथमा विभक्तिः एकवचनम् आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः एकवचनं घटे अकारान्तः पुल्लिंगः घटशब्दः सप्तमी विभक्तिः एकवचनं स्वल्पं विशेषणं जलं विशेष्यः तस्मिन् विशेषणं घटे विशेष्यः। किंतु उस घड़े में थोड़ा ही जल था। तेन तत्प्रति चंचुम नेतुम न सह न अशक्नोत। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं प्रति अव्ययः चंचुम उकारान्तः स्त्रीलिंगः चंचु शब्दः द्वितीया विभक्तिः एकवचनं नेतुम अव्ययः सह सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः अशक्नोत शक्लृ शक्तौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। उससे उसकी ओर चोंच ले जाने को वह समर्थ नहीं हुआ। एवं आशा निराशाभ्याम संकुलमभवत् तस्य चित्तम। एवं अव्ययः आशा निराशाभ्याम आकारान्तः स्त्रीलिंगः आशा निराशा शब्दः तृतीया विभक्तिः द्विवचनं संकुलम अकारान्तः नपुंसकलिंग संकुल शब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं चित्तम् अकारान्तः नपुंसकलिंग चित्तशब्दः प्रथमा विभक्तिः एकवचनं संकुलं विशेषणं चित्तं विशेष्यः। आशा च निराशा च आशा निराशय ताभ्याम आशा निराशाभ्याम। इस प्रकार आशा निराशाओं के द्वारा उसका चित्त विकृत हो गया। किमत्र क्रियताम किम सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्तिः एकवचनम् अत्र अव्ययः क्रियताम डुक्रिय करणे धातुः लोट लकार प्रथमपुरुषः एकवचनम्। यहाँ क्या किया जाना चाहिए। उपलब्धमप्युदकं पातुं न शक्नोमीति दैवस्य विपरीता गतिः। उपलब्धम अकारान्तः नपुंसकलिंग उपलब्ध शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः उदकम् अकारान्तः नपुंसकलिंग उदक शब्दः द्वितीया विभक्तिः एकवचनं पातुम् अव्ययः न अव्ययः शक्नोमि शक्लृ शक्तौ धातुः लट्लकार उत्तमपुरुषः एकवचनम् इति अव्ययः दैवस्य अकारान्तः नपुंसकलिंग दैवशब्दः षष्ठी विभक्तिः एकवचनं विपरीता आकारान्तः स्त्रीलिंगः विपरीता शब्दः प्रथमा विभक्तिः एकवचनं गतिः इकारान्तः स्त्रीलिंगः गतिशब्दः प्रथमा विभक्तिः एकवचनम् उपलब्धं विशेषणम् उदकं विशेष्यः विपरीता विशेषणं गतिः विशेष्यः। उपलब्ध जल को भी नहीं पी सक रहा हूं, भाग्य की विपरीत चाल है। कोनु खलु उपायो विधेयोत्र कह सर्वनाम पुल्लिंग किम शब्दः प्रथमा विभक्तिः एकवचनं नु अव्ययः खलु अव्ययः उपायः अकारान्तः पुल्लिंगः उपाय शब्दः प्रथमा विभक्तिः एकवचनं विधेयः अकारान्तः पुल्लिंगः विधेय शब्दः प्रथमा विभक्तिः एकवचनम् अत्र अव्ययः। कह विशेषणम् उपायः विशेष्यः विधेयः विशेषणम्। यहाँ कौन सा उपाय किया जाना चाहिए। इति विचार्य तम कुंभम भूमौ निपातयितुं तेन यत्नः कृतः। इति अव्ययः विचार्य अव्ययः तम सर्वनाम पुल्लिंग किम शब्दः सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं कुंभम अकारान्तः पुल्लिंगः कुंभ शब्दः द्वितीया विभक्तिः एकवचनं भूमौ इकारान्तः स्त्रीलिंगः भूमि शब्दः सप्तमे विभक्तिः एकवचनं निपातयितुम् अव्ययः तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं यत्नः अकारान्तः पुल्लिंगः यत्न शब्दः प्रथमा विभक्तिः एकवचनं कृतः अकारान्तः पुल्लिंगः कृत शब्दः प्रथमा विभक्तिः एकवचनम्।
तम विशेषणम कुंभम विशेष्यः, कृतः विशेषणम यत्नः विशेष्यः। ऐसे विचार के उस घड़े को भूमि पर गिराने को उसके द्वारा यत्न किया गया। परम गुरुरासीत् स कुंभः, परम अव्ययः, गुरु उकारान्तः पुल्लिंगः गुरु शब्दः, प्रथमा विभक्तिः एकवचनम्, आसीत् असभुवि धातुः लङ् लकार प्रथम पुरुषः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः, प्रथमा विभक्तिः एकवचनं, कुंभः अकारान्तः पुल्लिंगः कुंभ शब्दः, प्रथमा विभक्तिः एकवचनं, गुरुः सः विशेषणे, कुंभः विशेष्यः। पर वह घड़ा भारी था। तेन विफलः अभवत् तस्य परिश्रमः, तेन सर्वनाम नपुंसकलिंग तत्शब्दः, तृतीया विभक्तिः एकवचनं, विफलः अकारान्तः पुल्लिंगः विफल शब्दः, प्रथमा विभक्तिः एकवचनम्, अभवत् भूसत्तायां धातुः लङ् लकार प्रथम पुरुषः एकवचनं, तस्य सर्वनाम पुल्लिंग तत्शब्दः, षष्ठी विभक्तिः एकवचनं, परिश्रमः अकारान्तः पुल्लिंगः परिश्रम शब्दः, प्रथमा विभक्तिः एकवचनं। विफलः विशेषणं, परिश्रमः विशेष्यः। विगतः फलः यस्मात् तत् विफलः, सः विफलः, उससे उसका परिश्रम विफल हुआ। तदा भूमौ निस्संज एव अपतत्, खिन्नवदनः असौ ध्वांसः। तदा अव्ययः, भूमौ इकारान्तः स्त्रीलिंगः भूमि शब्दः, सप्तमी विभक्तिः एकवचनं, निस्संजः अकारान्तः पुल्लिंगः निस्संज शब्दः, प्रथमा विभक्तिः एकवचनम्, इव अव्ययः, अपतत् पत्रलृगतौ धातुः लङ् लकार प्रथम पुरुषः एकवचनं, खिन्नवदनः अकारान्तः पुल्लिंगः खिन्नवदन शब्दः, प्रथमा विभक्तिः एकवचनम्, असौ सर्वनाम पुल्लिंग अदस् शब्दः, प्रथमा विभक्तिः एकवचनं, ध्वांसः अकारान्तः पुल्लिंगः ध्वांस शब्दः, प्रथमा विभक्तिः एकवचनम्। निस्संजः खिन्नवदनः असौ विशेषणानि, ध्वांसः विशेष्यः। निर्गता संज्ञा यस्मात् सः निस्संजः, खिन्नं वदनं यस्य सः खिन्नवदनः। तब दुखी मुँह वाला वह कौवा भूमि पर चेतना रहित होकर गिर पड़ा। ततः कियतापि कालेन संज्ञां लब्ध्वा पुनरुपादिशत् सः वायसः घटोपान्ते। ततः अव्ययः कियता तकारान्तः पुल्लिंगः कियत् शब्दः, तृतीया विभक्तिः एकवचनम्, अपि अव्ययः, कालेन अकारान्तः पुल्लिंगः कालशब्दः, तृतीया विभक्तिः एकवचनं, संज्ञाम् आकारान्तः स्त्रीलिंगः संज्ञा शब्दः, द्वितीया विभक्तिः एकवचनं, लब्ध्वा अव्ययः, पुनः अव्ययः, उपाविशत् उपपूर्वक विषप्रवेशने धातुः लङ् लकार प्रथम पुरुषः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः, प्रथमा विभक्तिः एकवचनं, वायसः अकारान्तः पुल्लिंगः वायस शब्दः, प्रथमा विभक्तिः एकवचनं, घटोपान्ते अव्ययः, कियता विशेषणं कालेन विशेष्यः, सः विशेषणं वायसः विशेष्यः। उसके बाद कुछ समय पश्चात वह कौवा घड़े के समीप चेतना को प्राप्त होकर फिर बैठा। अंतर्भागे च यत् स्तोकम उदकम आसीत् तस्मिन् उपलम चंच्वा उद्धृत्य व्यसृजत्। अंतर्भागे अकारान्तः पुल्लिंगः अंतर्भाग शब्दः, सप्तमी विभक्तिः एकवचनं, च अव्ययः यत् सर्वनाम नपुंसकलिंग यत् शब्दः, प्रथमा विभक्तिः एकवचनं, स्तोकम अकारान्तः नपुंसकलिंग स्तोक शब्दः, प्रथमा विभक्तिः एकवचनं, उदकम अकारान्तः नपुंसकलिंग उदक शब्दः, प्रथमा विभक्तिः एकवचनं, आसीत् असभुवि धातुः लङ् लकार प्रथम पुरुषः एकवचनं, तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः, सर्वनाम नपुंसकलिंग तत्शब्दः, सप्तमी विभक्तिः एकवचनं, उपलम अकारान्तः पुल्लिंगः उपल शब्दः, द्वितीया विभक्तिः एकवचनं, चंच्वा उकारान्तः स्त्रीलिंगः चंचु शब्दः, तृतीया विभक्तिः एकवचनं, उद्धृत्य अव्ययः, व्यसृजत् विपूर्वक सृज विसर्गे धातुः लङ् लकार प्रथम पुरुषः एकवचनं। स्तोकम विशेषणम, उदकम विशेष्यः। अंदर के भाग में जो थोड़ा जल था उसमें
चोंच के द्वारा पत्थर उठाकर डाला। तेन उत्सारिताः कतिचित् जलकणाः आस्पृशंस् तस्य वदनम्। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनम्। उत्सारिताः अकारान्तः पुल्लिङ्गः, उत्सारित शब्दः प्रथमा विभक्तिः बहुवचनं। कतिचित् अव्ययः जलकणाः अकारान्तः पुल्लिङ्गः, जलकणशब्दः प्रथमा विभक्तिः बहुवचनम्। आस्पृशन् आङ् पूर्वक स्पृश संस्पर्शने धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। वदनम् अकारान्तः नपुंसकलिंग वदनशब्दः द्वितीया विभक्तिः एकवचनम्। उत्सारिताः विशेषणं, जलकणाः विशेष्यः। कतिचित् विशेषणम, उससे ऊपर आए हुए कुछ जलकण उसके चोंच को छुए। हन्त भो अनेनैव क्रमेण जीवनम् उपलभेय। हन्त अव्ययः, भोः अव्ययः, अनेन सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनम्। एव अव्ययः क्रमेण अकारान्तः पुल्लिङ्गः क्रमशब्दः तृतीया विभक्तिः एकवचनं। जीवनम् अकारान्तः नपुंसकलिंग जीवनशब्दः द्वितीया विभक्तिः एकवचनम्। उपलभेय उपपूर्वक दुलभश प्राप्तो धातुः विधिलिंग लकार उत्तम पुरुषः एकवचनम्। इसी क्रम से जीवन को प्राप्त करना चाहिए। इत्युक्त्वा जाताशः सः ध्वांसः पुनः पात्रे व्यसृजत् कांश्चित् उपलान्। इति अव्ययः उक्त्वा अव्ययः जाताशः अकारान्तः पुल्लिङ्गः जाताश शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। ध्वांसः अकारान्तः पुल्लिङ्गः ध्वांस शब्दः प्रथमा विभक्तिः एकवचनं। पुनः अव्ययः पात्रे अकारान्तः नपुंसकलिंग पात्र शब्दः सप्तमे विभक्तिः एकवचनं। व्यसृजत् विपूर्वक सृज विसर्गे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। कांश्चित् अव्ययः उपलान् अकारान्तः पुल्लिङ्गः उपलशब्दः द्वितीया विभक्तिः एकवचनं। जाताशः सः विशेषणे ध्वांसः विशेष्यः। कांश्चित् विशेषणम् उपलान् विशेष्यः। जाता आशा यस्य सः जाताशः। ऐसा बोलकर वह आशा को प्राप्त किया हुआ कौवा पुनः पात्र में कुछ पत्थरों को छोड़ा। अचिरात् कुंभस्याकण्ठमुदगच्छत् तलस्थं तत्सलिलम्। अचिरात् अव्ययः कुंभस्य अकारान्तः पुल्लिङ्गः कुंभशब्दः षष्ठी विभक्तिः एकवचनम्। आकण्ठम् अकारान्तः पुल्लिङ्गः आकण्ठशब्दः द्वितीया विभक्तिः एकवचनम्। उदगच्छत् उत्पूर्वक गमलरि गतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तलस्थम् अकारान्तः नपुंसकलिंग तलस्थ शब्दः प्रथमा विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। सलिलम् अकारान्तः नपुंसकलिंग सलिल शब्दः प्रथमा विभक्तिः एकवचनं। तलस्थं तत् विशेषणे सलिलं विशेष्यः। शीघ्र ही तलस्थ वह जल घड़े के कंठ को छुए। तदा परितुष्टेन मनसा सह तदपिबत्। तदा अव्ययः परितुष्टेन अकारान्तः नपुंसकलिंग परितुष्ट शब्दः तृतीया विभक्तिः एकवचनं। मनसा सकारान्तः नपुंसकलिंग मनस् शब्दः तृतीया विभक्तिः एकवचनं। सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। अपिबत् पापाने धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। परितुष्टेन विशेषणं मनसा विशेष्यः। तब वह उसको संतुष्ट मन से पिया। पर्याप्तं जलं पीत्वा सः अभाषत। पर्याप्तम् अकारान्तः नपुंसकलिंग पर्याप्त शब्दः द्वितीया विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिंग जल शब्दः द्वितीया विभक्तिः एकवचनं। पीत्वा अव्ययः सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। अभाषत भाषा व्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। पर्याप्तं विशेषणं जलं विशेष्यः। पर्याप्त जल को पीकर वह बोला,
अहो उद्यमस्येदं फलम्, अहो अव्ययः उद्यमस्य। अकारान्तः नपुंसकलिंग उद्यम शब्दः षष्ठी विभक्तिः एकवचनम् इदं सर्वनाम नपुंसकलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं फलम् अकारान्तः नपुंसकलिंग फलशब्दः प्रथमा विभक्तिः एकवचनम् इदं विशेषणं फलं विशेष्यः। ओहो यह परिश्रम का फल है। प्राणिभिः सततम् उद्यमशीलैर्भाव्यम्, प्राणिभिः नकारान्तः पुल्लिङ्गः प्राणिन् शब्दः तृतीया विभक्तिः बहुवचनं सततम् अव्ययः उद्यमशीलैः अकारान्तः पुल्लिङ्गः उद्यमशील शब्दः तृतीया विभक्तिः बहुवचनं भाव्यम् अकारान्तः नपुंसकलिंग भाव्य शब्दः प्रथमा विभक्तिः एकवचनम्। प्राणियों के द्वारा निरंतर उद्यमशील होना चाहिए। कदा कथं वा प्रयत्नः सफलः भविष्यति इति न प्रथमं ज्ञायते। कदा अव्ययः कथम् अव्ययः वा अव्ययः प्रयत्नः अकारान्तः पुल्लिङ्गः प्रयत्नशब्दः प्रथमा विभक्तिः एकवचनं सफलः अकारान्तः पुल्लिङ्गः सफलशब्दः प्रथमा विभक्तिः एकवचनं भविष्यति भूसत्तायां धातुः लृट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः न अव्ययः प्रथमम् अकारान्तः नपुंसकलिंग प्रथमशब्दः प्रथमा विभक्तिः एकवचनं ज्ञायते ज्ञ अवबोधने धातुः लट् लकार प्रथमपुरुषः एकवचनम्। सफलः विशेषणं प्रयत्नः विशेष्यः। कब कैसे प्रयत्न सफल होगा ऐसे पहले नहीं जाना जाता है। उद्यमं साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्। उद्यमम् अकारान्तः नपुंसकलिंग उद्यम शब्दः प्रथमा विभक्तिः एकवचनं साहसम् अकारान्तः नपुंसकलिंग साहस शब्दः प्रथमा विभक्तिः एकवचनं धैर्यम् अकारान्तः नपुंसकलिंग धैर्य शब्दः प्रथमा विभक्तिः एकवचनं बुद्धिः इकारान्तः स्त्रीलिंगः बुद्धि शब्दः प्रथमा विभक्तिः एकवचनं शक्तिः इकारान्तः स्त्रीलिंगः शक्ति शब्दः प्रथमा विभक्तिः एकवचनं पराक्रमः अकारान्तः पुल्लिंगः पराक्रम शब्दः प्रथमा विभक्तिः एकवचनं षट् संख्यावाची षट् शब्दः प्रथमा विभक्तिः बहुवचनम् एते सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं यत्र अव्ययः वर्तन्ते वृतुवर्तने धातुः लट् लकार प्रथमपुरुषः बहुवचनं तत्र अव्ययः देवः अकारान्तः पुल्लिंगः देवशब्दः प्रथमा विभक्तिः एकवचनं सहायकृत् तकारान्तः पुल्लिंगः सहायकृत् शब्दः प्रथमा विभक्तिः एकवचनं सहायं करोति इति सहायकृत्। उद्यम साहस धैर्य बुद्धि शक्ति पराक्रम ये छह जिसमें होते हैं उसमें परमात्मा सहायता करने वाला होता है। इति षोडशः पाठः।